नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये एकं नूतनं रैल् निस्थानमपि आगच्छति। एर्नाकुलं मण्डले नेडुम्बाश्शेरी विमानपत्तनसमीपे एव अङ्गमाली आलुवा रैल् निस्थानयोः मध्ये नव रैल् निस्थानस्य आरम्भः करोति। केरळराज्ये विमानपत्तनस्य समीपस्थं रैल् निस्थानमिति ख्यातिश्च नेडुम्बाश्शेरी विमानपत्तनस्य लभ्यते। रैल् निस्थानदेशात् विमानपत्तनं यावत् वाहनं विना आगन्तुं शक्यते इति विशेषता अपि अस्ति। विमानपत्तनदेशे जलमेट्रो संविधानमपि आगच्छति। अस्य साध्यतापठनं च कोचिन् रैल् मेट्रो लिमिटेड् संघः KMRL प्रारभत। विमानपत्तन समीपे वर्तमाने चेङ्गल्देश-कुल्यारथ्यायां फेरी यानस्य सेवनं कर्तुमेव उद्देशः। त्रिमासाभ्यन्तरे हैड्रोलिक् पठनं पूर्तीकरिष्यति। ततः परं चेङ्गल्-कुल्यादः प्रधानजलमार्गं सज्जीकर्तुम् आवश्यकनिर्देशानि KMRL केरळसर्वकारं प्रति समर्पयति। अतः परं कुल्याविकासपद्धतिः आरब्धुं शक्यते इति KMRL मुख्यनिर्वाहकः श्री सजन P. जॉन प्रास्तौत्। विഴിഞ്ഞം नावायिकुळम् औटर् रिङ्ग् रोड् वाहनप्रस्थानरथ्यायाः निर्माणविषये NH 866 अथवा 665 रथ्यायाः निर्णये पुरोगतिं प्राप्नोति। निर्दिष्टपद्धतिरथ्यायां परिवर्तनं विना परिस्थितिसौहार्द्यरीत्या च निर्माणं कर्तुं श्री पिनरायि विजयन् महोदयः केन्द्ररथ्यामन्त्रिणा श्री नितिन् गडकरी महोदयेन साकं सम्भाषणं कृतवान् अस्ति। यदि कर्मपथम् आगच्छति तर्हि अनुबन्धदेशेषु 34 सहस्रकोटिरूप्यकाणां विकासनपद्धतिः च आगच्छेयुः। धन्यवादः।